तो एबे आमे 14 दिन साधनार द्वितीय दिन। तो आज आमे श्री परम ज्योति भगवती भगवान को शिव शंभुंक रूप में आमे साधना करवा। समस्ते आखि बंद कर। तो एबे आमे समस्ते श्री भगवती भगवान को आमे शिव शंभु पार्वती रूप में आम हृदय को आह्वान करवा। एवं श्री भगवान किछि नाम भितर आह्वान करवा। मनुष्यर विजय तार ईश्वर निकटरे समर्पण हेबा ही तार विजय। भानुसहस्रकोटिसदृशं ज्योतिर्मयं मङ्गलम् तप्तः काञ्चन सन्निभम् अगणित गुणे पूर्णं च चिद्रूपिणम् ब्रह्मा विष्णु महेश देव मुनि दिक्पालादिभिः सेवितम् भगवन्तं पुरुषोत्तमं च परमात्मानन्द सच्चिन्मयम् भूवासं करुणानिधिं नरतनं धृत्वा महाकरुणया लोकोद्धारणकार्य हेतुजनितं श्रीसत्यलोकाधिपम् वैदर्भी जगद्भपावनकृतं श्रीवरदराजात्मजम् जीवाश्रमपतिं शङ्करप्रियसखं पद्मावतीनायकम् नानावर्णसुवस्त्रशोभिततनुं श्रीभगवती वल्लभम् भगवति दक्षिणसंस्थितं शिवमयं नानाद्भुतैर्हर्षदम् कारुण्यामृतपूर्णवक्त्रजलजं मन्दस्मितं सुन्दरम् पङ्केरुहसमकोमलाङ्घ्रियुगलं भगवत्पदं चिन्तयेत् खम्भोमिर्जलवायुरग्निरधिपं चन्द्रार्कनेत्रं प्रभुं श्रीमूर्तिस्थितं वाञ्छितार्थवरदं लीलाविनोदप्रियं जीवन्मुक्तिप्रदं च मोक्षवरदम् आनन्दसन्दायिनं वन्देऽहं कलिकल्मषघ्नमजितं दीक्षाप्रदं चिन्मयम् भक्त्या पूरितभक्तहृन्निवसितं भक्तिप्रियं भक्तिदम् साक्षात्कार महाप्रसादवरदम् एकत्वबोधप्रदम् आत्मज्ञानकरं परात्परतरं चानात्ममायाहरम् तं शरणागतवत्सलं प्रणमत भगवन्तमेवाश्रये। ॐ ध्यानम्। भानुसहस्रकोटिसदृशं ज्योतिर्मयं मङ्गलम् तप्तः काञ्चन सन्निभम् अगणित गुणे पूर्णं च चिद्रूपिणम् ब्रह्मा विष्णु महेश देव मुनि दिक्पालादिभिः सेवितम् भगवन्तं पुरुषोत्तमं च परमात्मानन्द सच्चिन्मयम् भूवासं करुणानिधिं नरतनुं धृत्वा महाकरुणया लोकोद्धारणकार्य हेतुजनितं श्रीसत्यलोकाधिपम् वैदर्भी जगद्भपावनकृतं श्रीवरदराजात्मजम् जीवाश्रमपतिं शङ्करप्रियसखं पद्मावतीनायकम् नानावर्णसुवस्त्रशोभिततनुं श्रीभगवती वल्लभम् भगवति दक्षिणसंस्थितं शिवमयं नानाद्भुतैर्हर्षदम् कारुण्यामृतपूर्णवक्त्रजलजं मन्दस्मितं सुन्दरम् पङ्केरुहसमकोमलाङ्घ्रियुगलं भगवत्पदं चिन्तयेत् खम्भोमिर्जलवायुरग्निरधिपं चन्द्रार्कनेत्रं प्रभुं श्रीमूर्तिस्थितं वाञ्छितार्थवरदं लीलाविनोदप्रियं जीवन्मुक्तिप्रदं च मोक्षवरदम् आनन्दसन्दायिनं वन्देऽहं कलिकल्मषघ्नमजितं दीक्षाप्रदं चिन्मयम् भक्त्या पूरितभक्तहृन्निवसितं भक्तिप्रियं भक्तिदम् साक्षात्कार महाप्रसादवरदम् एकत्वबोधप्रदम् आत्मज्ञानकरं परात्परतरं चानात्ममायाहरम् तं शरणागतवत्सलं प्रणमत भगवन्तमेवाश्रये। ॐ ध्यानम्। भानुसहस्रकोटिसदृशं ज्योतिर्मयं मङ्गलम् तप्तः काञ्चन सन्निभम् अगणित गुणे पूर्णं च चिद्रूपिणम् ब्रह्मा विष्णु महेश देव मुनि दिक्पालादिभिः सेवितम् भगवन्तं पुरुषोत्तमं च परमात्मानन्द सच्चिन्मयम् भूवासं करुणानिधिं नरतनुं धृत्वा महाकरुणया
लोकोद्धारणकार्यहेतुजनितं श्रीसत्यलोकाधिपम् वैदर्भी निजगर्भपावनकृतं श्रीवरदराजात्मजम् जीवाश्रमपतिं शङ्करप्रियसखं पद्मावतीनायकम् नानावर्णसुवस्त्रशोभिततनुं श्रीभगवती वल्लभम् भगवति दक्षिणसंस्थितं शिवमयं नानाद्भुतैर्हर्षदम् कारुण्यामृतपूर्णभक्त्रजलजं मन्दस्मितं सुन्दरम् पङ्केरुहसमकोमलाङ्घ्रियुगलं भगवत्पदं चिन्तयेत् खम्भोमिर्जलवायुरग्निरधिपं चन्द्रार्कनेत्रं प्रभुं श्रीमूर्तिस्थितं वाञ्छितार्थवरदं लीलाविनोदप्रियं जीवन्मुक्तिप्रदं च मोक्षवरदम् आनन्दसन्दायिनम् वन्देऽहं कलिकल्मषघ्नमजितं दीक्षाप्रदं चिन्मयम् भक्त्या पूरितभक्तहृन्निवसितं भक्तिप्रियं भक्तिदम् साक्षात्कारमहाप्रसादवरदम् एकत्वबोधप्रदम् आत्मज्ञानकरं परात्परतरं चानात्ममायाहरं तं शरणागतवत्सलं श्री वैदेश्वर से वैद्य से शिवशंकर से पार्वती को आम हृदयर मंदिर को डाकिबा। हे शिवशंकर, हे भगवती भगवान, हे परम ज्योति, मो हृदय थिबा जहाँ भी कलुषमा, मो भितर जहाँ भी वेल्थ प्रोब्लेम, हेल्थ प्रोब्लेम अच्छी ताको आपण ई 14 दिन ठीक कर दियंतु कही समस्त प्रार्थना करिबा। Chandra
ଆରାଧନା କରିବା। ଏବେ ଆମେ ଭଜନରେ ଲୀନ ହୋଇଯିବା ଭଜନ ପ୍ରିୟଙ୍କ ପାଖରେ। తల్లిదండ్రి కురువు నీవే, తోడు నీడ నీవే. తల్లిదండ్రి కురువు నీవే, తోడు నీడ నీవే. ధరణి ఎల్ల పాలన చేసే పరం జ్యోతిని సాకు ఇక చాలును రామయ్య, దాసులను బ్రోవగ రామయ్య. సాకు ఇక చాలును రామయ్య, దాసులను బ్రోవగ రామయ్య. తెలియతరమా పలుక వశమా నీదు మహిమా రాఘవ. రామనీల మేఘ శ్యామ కోదండరా, రఘుకులాది శోభ పరం ధామ సార్వభౌమ. నీలమేఘ శ్యామ రఘురాం రాం రాం రఘురాం, జయ రాం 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 జయ రాం. రఘురాం రాం రాం రఘురాం, జయ రాం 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 జయ రాం. सच्चिदानंद परब्रह्मा सर्वदेव परम ज्योति शिव शंकर भगवती भगवान अनुग्रहीत श्री भगवते नमः, श्री भगवते नमः। Oh